श्रीशनिवज्रपञ्जरकवचं नीलाम्बरो नीलवपुः किरीटे गृद्धस्थितास्त्रकरो धनुष्मान चतुर्भुजा शूर्यसुता प्रसन्ना सदा मम श्या वरदः प्रशान्तः ब्रह्म उवाच शृणुध्वं ऋषय सर्वे महत। कवचं शनिराजस्य शौरेदमनुत्तमं कवचं देवतावाशं वज्रपञ्जर्षङ्गकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् श्रीशनिश्चरः पातु भालं मे सूर्यनन्दनः छायात्मजः पातु पातु कर्णो यमानुजः नाशाम्बैवश्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुज स्कन्दौ पातु शनैश्चैव करु पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षे पात्व सितस्त था। पते पातु सितस्तथा नाभिं गृहपते पातु मन्दः पातु कटिं तथा उरुममातकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः फलश्रुतिः इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्तो मृत्युस्थानगतोऽपि वा कलत्रस्तो गतो वापि सुप्रेतस्तु सदाशनिः अष्टमस्तो सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न जायते क्वचित् इत्येतकवचं दिव्यं शौरे यन्निर्मितं पुरा द्वादशा अष्टजन्मस्त नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वन्नाशयते प्रभुः ब्रह्म उवाच शृणुध्वं मृषय सर्वे शनिपीडाहरमहत् कवचं शनिराजस्य शौरेदमनुत्तमं कवचं देवतावाशं वज्रपञ्चर्षङ्गकं शनिश्चरप्रीतिकरं सर्वसौभाग्यदायकम् श्री श्रेशनेश्चरः पातु भालं मे सूर्यनन्दनः नेत्रेच्छायात्मजः पातु पातु कर्णो यमानुजः नाशाम्बैवश्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुज स्कन्दौ पातु शनैश्चैव करु पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षे सितस्त पातु सितस्तथा नाभिं गृहपते पातु मन्दः पातु कटिं तथा उरुममातकः पातु यमो यमोजानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि शर्वाणि रक्षेन्मे सूर्यनन्दनः फलश्रुतिः इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्तो मृत्युस्थानगतो पिता व्ययजन्मद्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्तो गतो वापि सुप्रेतस्तु सदा शनिः अष्टमस्तु सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडाजायते क्वचित् कवचं दिव्यं शौरे पुरा द्वादशाष्टजन्मस्त नाशयते सदा जन्मलग्नस्थितान् दोषान् नाशयते प्रभुः इति श्रीब्रह्माण्डपुराणे ब्रह्मनार्दसंवादे सनि वज्रपञ्जरकवचं सम्पूर्णम्